ओम श्री कृष्ण परब्रह्मणे नमः। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता सप्तदशोऽध्यायः। सप्तदशोऽध्यायः। श्रद्धात्रयविभागयोगः। श्रद्धात्रयविभागयोगः। श्रीभगवानुवाच श्रीभगवानुवाच यज्ञे तपसि दाने च यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते। स्थितिः सदिति चोच्यते। कर्म चैव तदर्थीयम् कर्म चैव तदर्थीयम् सदित्येवाभिधीयते। सदित्येवाभिधीयते। यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते। यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते। कर्म चैव तदर्थीयं सदित्येवाभिधीयते। कर्म चैव तदर्थीयं सदित्येवाभिधीयते। यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते। कर्म चैव तदर्थीयं सदित्येवाभिधीयते। यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते। कर्म चैव तदर्थीयं सदित्येवाभिधीयते। अश्रद्धया हुतं दत्तम् अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ। असदित्युच्यते पार्थ। न च तत्प्रेत्य नो इह। न च तत्प्रेत्य नो इह। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ। न च तत्प्रेत्य नो इह। असदित्युच्यते पार्थ। न च तत्प्रेत्य नो इह। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ। न च तत्प्रेत्य नो इह। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ। न च तत्प्रेत्य नो इह। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। अथ अष्टादशोऽध्यायः। अथ अष्टादशोऽध्यायः। मोक्षसंन्यासयोगः। मोक्षसंन्यासयोगः। अर्जुन उवाच अर्जुन उवाच संन्यासस्य महाबाहो संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। तत्त्वमिच्छामि वेदितुम्। त्यागस्य च हृषीकेश त्यागस्य च हृषीकेश पृथक् केशिनिषूदन। पृथक् केशिनिषूदन। संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम्। त्यागस्य च हृषीकेश पृथक् केशिनिषूदन।
त्यागस्य च हृषीकेश पृथक् केशिनिषूदन सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च हृषीकेश पृथक् केशिनिषूदन सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् त्यागस्य च हृषीकेश पृथक् केशिनिषूदन श्रीभगवानुवाच श्रीभगवानुवाच काम्यानां कर्मणां न्यासम् काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागम् सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः प्राहुस्त्यागं विचक्षणाः काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः त्याज्यं दोषवदित्येके त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म यज्ञदानतपः कर्म न त्याज्यमिति चापरे न त्याज्यमिति चापरे त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे यज्ञदानतपः कर्म न त्याज्यमिति चापरे त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानः तपः कर्म न त्याज्यमिति चापरे त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे हरिः ओम तत्सत् हरिः ओम तत्सत्।